फलं नास्ति। लेखनी अस्ति, लेखनी नास्ति। चषकः अस्ति, जलं नास्ति, जलं नास्ति। धनस्यूतः, धनस्यूतः अस्ति, धनं नास्ति, धनं नास्ति। बुद्धिः नास्ति, बुद्धिः अस्ति, बुद्धिः अस्ति, अस्ति नास्ति। कृष्णफलकम् अस्ति, पुस्तकम् अस्ति। कृष्णफलकम् अत्र अस्ति, पुस्तकं तत्र अस्ति। कृष्णफलकम् अत्र अस्ति, पुस्तकं तत्र अस्ति। पुस्तकम् अत्र अस्ति, कृष्णफलकं तत्र अस्ति। रामकृष्णः तत्र अस्ति। रामकृष्णः कुत्र अस्ति? बालगंगाधरतिलकः कुत्र अस्ति? राजेन्द्रप्रसादः कुत्र अस्ति? अम्बेडकरः कुत्र अस्ति? उत्तमम्। आसन्दः तत्र अस्ति। आसन्दः कुत्र अस्ति? सरस्वती कुत्र अस्ति? उत्तमम्। दिनकरः कुत्र अस्ति? दिनकरः तत्र अस्ति। दिनकरः अत्र अस्ति। उदयनः अत्र अस्ति। दिनकरः कुत्र अस्ति? दिनकरः अत्र अस्ति। उत्तमम्। श्रेयसः कुत्र अस्ति? श्रेयसः अत्र अस्ति। शान्तला कुत्र अस्ति? शान्तला अत्र अस्ति। चन्द्रिका कुत्र अस्ति? चन्द्रिका अत्र अस्ति। राजेश्वरी कुत्र अस्ति? राजेश्वरी अत्र अस्ति। इन्दुशेखरः कुत्र अस्ति? इन्दुशेखरः अत्र अस्ति। उपनेत्रं कुत्र अस्ति? उपनेत्रम् अत्र अस्ति। कुत्र अस्ति? अत्र अस्ति। बहु समीचीनं। लेखनी कुत्र अस्ति? लेखनी अत्र अस्ति। युतकं कुत्र अस्ति? युतकम् अत्र अस्ति। धनं कुत्र अस्ति? धनम् अत्र अस्ति। समीचीनं। कङ्कणं कुत्र अस्ति? कङ्कणम् अत्र अस्ति। कण्ठहारः कुत्र अस्ति? कण्ठहारः अत्र अस्ति। तिलकं कुत्र अस्ति? तिलकम् अत्र अस्ति। करवस्त्रं कुत्र अस्ति? करवस्त्रम् अत्र अस्ति। धनस्यूतः कुत्र अस्ति? धनस्यूतः अत्र अस्ति। घटी कुत्र अस्ति? घटी अत्र अस्ति। घटी अत्र अस्ति। घटी कुत्र अस्ति? घटी अत्र अस्ति। बहु समीचीनं। सरस्वती तत्र अस्ति। जवनिका, जवनिका, जवनिका तत्र अस्ति। जवनिका कुत्र अस्ति? जवनिका तत्र अस्ति। उदयनः अत्र अस्ति। वायुः सर्वत्र अस्ति। वायुः कुत्र अस्ति? वायुः सर्वत्र अस्ति। भगवान् सर्वत्र अस्ति। भगवान् कुत्र अस्ति? भगवान् सर्वत्र अस्ति। प्रकाशः कुत्र अस्ति? प्रकाशः सर्वत्र अस्ति। आकाशः कुत्र अस्ति? आकाशः सर्वत्र अस्ति। चषकः, चषकः अस्ति। चषकः अत्र अस्ति। जलं नास्ति। जलम् अन्यत्र अस्ति। अत्र नास्ति, अन्यत्र अस्ति। जलम् अन्यत्र अस्ति। भवतः मित्रं कुत्र अस्ति? मम मित्रम् अन्यत्र अस्ति। उत्तमम्। भवतः वाहनं कुत्र अस्ति? मम वाहनम् अन्यत्र अस्ति।
भवत्याः पुत्री कुत्र अस्ति? मम पुत्री अन्यत्र अस्ति। भवत्याः पतिः कुत्र अस्ति? मम पतिः अन्यत्र अस्ति। भवत्याः सखी कुत्र अस्ति? मम सखी अन्यत्र अस्ति। उत्तमं। जलं कुत्र अस्ति? अन्यत्र अस्ति। अन्यत्र अस्ति। पुरुषाः एकत्र उपविशन्ति। पुरुषाः एकत्र उपविशन्ति। महिलाः एकत्र उपविशन्ति। महिलाः एकत्र उपविशन्ति। इदानीम् अहं वदामि, अभिनयं करोमि, भवन्तः अपि वदन्तु, अभिनयं कुर्वन्तु। अत्र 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 तत्र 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 कुत्र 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 सर्वत्र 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 अन्यत्र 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 एकत्र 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 एकत्र